नमस्काराः सुधीवराः सर्वेषां भवतां कौमुद्याः तिङन्तप्रकरणपाठे हार्दिकं स्वागतम् अस्ति। विगते पाठे श्रीधू शास्त्रे माङ्गल्ये च इति धातोः उदित्वफलं दर्शयितुम् इडविकल्पविधायकं सूत्रं स्वरति सूति सूयति धूयोदितो वा इति प्रक्रान्तमासीत्। तस्य व्याख्यानम् असम्पूर्णम् अस्ति। तद् इदानीं सम्पाद्यते। स्वरतिः उक्तः श्री शब्दोपतापयोः बहुवादिकः धातुः वर्तते। सूतिः शों प्राणिगर्भविमोचने आदादिकः लुग्विकरणः। सूयतिः शों प्राणिप्रसवे दैवादिकः क्षणविकरणः। सूति सूयत्योः पृथक् पृथक् ग्रहणं किमर्थम् इति उक्तमेव आसीत्। पुनः तस्य पुनरुक्तिः न कार्या। स्पष्टतया अवगतो नु सूति सूयत्योः द्वयोरपि ग्रहणं किमर्थम्। यदि सु इति निरनुबन्धकः उच्चार्येत तदा तस्यैव ग्रहणं स्यात् तौदादिकस्य सुबतेः, न तु आदादिकदैवादिकयोः निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणम् इति परिभाषया। यदि सानुबन्धकः उच्चार्येत सूङ् इति तदा लुग्विकरणयोरलुग्विकरणस्यैव इति परिभाषया अलुग्विकरणः यः सूयतिः तस्यैव ग्रहणं स्यात्, आदादिकस्य न स्यात्। अतः पृथक् पृथक् तयोः ग्रहणम् आवश्यकम्। अग्रे वर्तते धूय। अत्रैव विरामः आसीत्। धूय धातवः अनेके सन्ति। तत्र कश्चन अननुबन्धकः अपि अस्ति, अन्ये केचन सानुबन्धकाः अपि सन्ति। अत्र सानुबन्धकस्य ग्रहणम् अस्ति। धूय इतः ग्रहणम् अस्ति। अतः निरनुबन्धकस्य ग्रहणम् अत्र न भविष्यति। निरनुबन्धकोऽपि धू विधूनने इति धातुः वर्तते तुदादिगणे। तस्य ग्रहणम् अत्र नास्ति, यतोहि धूय इति सानुबन्धक पाठो वर्तते। यः ईत् धातुः अस्ति सानुबन्धकः, तस्य ग्रहणम् अत्र अस्ति। धू विधूनने इति निरनुबन्धकः अस्ति, तस्य ग्रहणम् अत्र नास्ति। निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणम्। यदा निरनुबन्धकग्रहणं भवति तदा निरनुबन्धकस्यैव ग्रहणं भवति। अत्र तु सानुबन्धकग्रहणम् अस्ति, अतः सानुबन्धकस्यैव ग्रहणं भविष्यति। तेन धूविधूनने इति यः तौदादिकः सः सेट् एव वर्तते। उदित्वात् उदित्वात् नहीं, ऊकारान्तत्वात् धूविधूनने इति शेट् वर्तते, न तु वेट्। अन्ये ये धूय धातवः सन्ति ते वेट्काः सन्ति। ते के सन्ति? धूय धातुः कुत्र कुत्र कस्मिन् कस्मिन् गणे आगच्छति।
इति ज्ञातव्यम्। धूयकम्पने इति धातुः स्वादिगणे वर्तते। इत्वात् उभयपदी अस्ति, अतः धूनोति धूनुते इति रूपद्वयं भवति। परस्मैपदे धूनोति, आत्मनेपदे धूनुते। इदमपि ज्ञातव्यं यत् तत्र ह्रस्वोकार विशिष्टः अपि धातुः अस्ति धूयकम्पने। तस्य रूपं भवति धुनोति धुनुते। द्वयोः धात्वोः एकत्र ह्रस्वः उकारः, अन्यत्र दीर्घः इकारः। अत्र दीर्घोकार विशिष्टस्य ग्रहणम् अस्ति धूय, ह्रस्वोकार विशिष्टस्य ग्रहणं नास्ति, सः अनिट् वर्तते। दीर्घोकार विशिष्टः धूय सेट् वर्तते। यदि इदं सूत्रं न स्यात् तर्हि सेट् स्यात्, परन्तु तस्य सेट् कत्वं बाधित्वा अनेन सूत्रेण इति विकल्पः क्रियते, अतः पेटकः संजायते। कः? धूयकम्पने इति स्वादिगण पठितो धातुः। अयं धूय धातुः कंपनार्थकः एव क्रियादौ अपि वर्तते। क्रियादिगणे स्न विकरणो भवति, अतः तत्र रूपं भवति धुनाति धुनीते। धातौ उकारः दीर्घः अस्ति, किन्तु प्रयोगे उकारः ह्रस्वो भवति। वादीनां ह्रस्वः इति सूत्रेण स्न प्रत्यये परे ह्रस्व विधानात् रूपं भवति धुनाति धुनीते। धूय कंपने इति धातुः चुरादौ अपि वर्तते। तत्र चुरादिभ्यो णिच् इति स्वार्थिके णिचि परे धूय प्रीणोर्नुग् वक्तव्यः इति वार्तिकेन नुगागमे कृते धूनि इति ण्यन्तो धातुर्भवति। तस्मात् लटि रूपं भवति धूनयति। किन्तु तत्र णिच् आधृषीयत्वात् विकल्पेन भवति। आधृषाद् वा इति गणसूत्रेण विकल्पेन भवति णिच्। निज भावे शपि विकरणे कृते रूपं भवति धवति धवते। एते धूय धातवः सन्ति, त्रिषु गणेषु पठिताः। स्वादौ, क्रियादौ, चुरादौ च। चुरादौ णिज् विकल्पः अस्ति, अतः णिज भाव पक्षे अस्य सूत्रस्य उदाहरणं भविष्यति। णिचि तु न, तत्र धूनि इति धातोः अनेकाश्कत्वात् तत्र इदं सूत्रं न प्रवर्तते। यह अहित वर्तते तुदादौ धू विधूनने तस्यापि ग्रहणम् अत्र नास्ति। एतेषां सर्वेषां धू धातूनाम् एकस्मिन् पद्ये उदाहरणं प्रदत्तम् अस्ति। अतीव सुन्दरं तत् पद्यं प्रतिभाति। तत् भवतां श्रोतॄणां संज्ञानार्थं वच्मि। अत्रैव कौमुद्यां चुरादि प्रकरणे धूय धातु प्रसंगे तत्पद्यम् आयास्यति। ग्रंथकारेण स्वयं मूले एव उल्लिखितं वर्तते चुरादौ। अत्रैव श्रावयामि। धूनोति चंपकवनानि धुनोत्यशोकम् चूतं धुनाति धुवति स्फुटिताति मुक्तम्।
वायुर्विधूनयति चंपक पुष्परेणून् यत् कानने धवति चंदन मंजरीश्च। द्वि धातूनां परस्मैपदे एव अत्र पाठो वर्तते। आत्मने पदप्रयोगाणां पाठः अत्र पद्ये नास्ति। तत्र धूनोति स्वादिगण पठितस्य दीर्घोकारान्तस्य ग्रहणं रूपम् अस्ति धूनोति। तत्रैव ह्रस्वकारवतः अपि ग्रहणम् अस्ति धूनोति। धूनोति चंपकवनानि धूनोत्यशोकम्। स्वादिगण पठितयोः द्वयोः धातोः रूपं तत्र आगतम्। चूतं धुनाति धुनाति इति क्रियादिगण पठितस्य रूपम् अस्ति। धुवति स्फुटिताति मुक्तं धुवति इति तौदादिकस्य धूविधूनने इत्यस्य अयिन्तः ग्रहणम् अस्ति। निरनुबन्धकस्य ग्रहणम् अस्ति धुवति। वायुर्विधूनयति विधूनयति इति चौरादिकस्य ण्यन्तस्य रूपं दर्शितम्। यत् कानने धवति धवति इति चौरादिकस्यैव निजभाव पक्षे शपि रूपं दर्शितम्। यत् कानने धवति चंदन मंजरीश्च। परस्मैपदे सर्वेषां धातूनां प्रयोगाः अत्र दर्शिताः। धूनोति कंपयति चालयति। पद्यम हृदयम अस्ति न, सुंदरम अस्ति कि नहीं अस्ति। पठिष्यन्ति चुरादिगणे। तद्धूय धातोः परस्य बलाद्यार्धातुकस्य इडागमो भवति विकल्पेन अनेन सूत्रेण। अनन्तरं वर्तते उदित ऊत इत यस्य स उदित। उदितः धातवः बहवः सन्ति धातुपाठे पठिताः। तेभ्यः सर्वेभ्यः उदितभ्यः धातुभ्यः परस्य बलाद्यार्धातुकस्य इडागमो भवति विकल्पेन। यथा अत्रैव उदित धातुः पठितः। षिधु शास्त्रे मांगल्ये च उकारस्य इत्संज्ञकत्वात् अयं धातुः उदित वर्तते। उदित्वस्य फलं किं? त इदमेव फलं यद् उदित्वात् अस्मात् धातोः परस्य बलादेः अर्धधातुकस्य इडागमः यः अर्धधातुकस्य बलादेः इति सूत्रेण नित्यं प्राप्तः तं नित्य प्राप्तम इडागमं बाधित्वा अनेन सूत्रेण विकल्पेन इडागमो भवति। अतः सर्वत्र सर्वेषु लकारेषु यत्र यत्र बलाद्यार्धातुकाः प्रत्ययाः सन्ति तत्र सर्वत्र रूपद्वयं भविष्यति। उदितः धातवः केचन उदाहरणतया ज्ञातव्याः। अयम् अस्ति उदित षिधु। तथैव प्रसिद्धाः ये धातवः सन्ति अतितरां ते उच्यन्ते गुपु रक्षणे गोपायति। गुपु धूप विच्छिपणिपनिभ्य आय इत्यनेन आय प्रत्यये गोपाय इत्यस्य धातु संज्ञायां लटि रूपं भवति गोपायति। आर्धातुकेषु प्रत्ययेषु आयादय आर्धातुके वा इति आय प्रत्ययः विकल्पेन भवति। आय प्रत्यये सति आय प्रत्ययान्तो धातुः गोपाय इति भवति। तस्य तु नित्यमेव इडागमः भविष्यति। परन्तु आय प्रत्यया भावे सति यदा गुपधातोः रूपं प्रचलिष्यति तदा बलादेः आर्धातुकस्य इडागमः विकल्पेन भविष्यति। अतएव लुटि आय प्रत्यय पक्षे रूपं भवति गोपायिता एकमेव।
आय प्रत्यय भाव पक्षे रूपद्वयम भविष्यति। इडागमे सति गोपिता, इडागमा भावे गोप्ता। एवमेव गुहु संवरणे अस्ति गुहति गुहते रूपद्वयम् उभयपदित्वात् तस्य लुटि इडागम पक्षे गुहिता, इडागमा भाव पक्षे गोढ़ा। यतो हि इडागम पक्षे उपधायाः गुणं बाधित्वा उत्वं भवति ऊकारादेश, यथा लटि भवति गुहति गुहति। ऊदुपधाया गुहः इति सूत्रेण उपधायाः उकारस्य गुणं बाधित्वा ऊकारादेशो भवति। ऊकारादेशे सति गुणो भवितुं नार्हति लघुपदत्वाभावात्। तथैव लुटि अपि इडागमे सति उपधायाः उकारस्य ऊकारादेशे रूपं भवति गुहिता। इडागमा भावे गुणो भवति, तत्र रूपं भवति गूढ़ा। कस्य रूपम् अस्ति? गुहु संवरणे इति धातुः। गाहु विलोडने इति धातुः वर्तते। गाहते लटि रूपं भवति, लुटि गाहिता गाढ़ा। कृपु सामर्थ्ये उदित वर्तते, लटि रूपं भवति कल्पते। कृपोरोल इत्यनेन रेफस्य लकारादेशो भवति कल्पते। लुटि त्रीणि रूपाणि भवन्ति। अयं धातुः यद्यपि आत्मनेपदी अस्ति तथापि लुटि लकारे लुटि च क्लिपः इति सूत्रेण विकल्पेन परस्मैपदम् अपि भवति। परस्मैपदे तासि च क्लिपः इति सूत्रेण इडागमः नित्यं भवति, रूपं भवति कल्पितासि। इडागमा भावे परस्मैपदा भावे आत्मनेपदे इद विकल्पो भवति इति कल्पितासे, इद भावे कल्पतासे इति रूपद्वयं भवति। एवमेव बहवः धातवः सन्ति। कति धातवः उदाहरणीयाः? अक्षु व्याप्तौ, अशु व्याप्तौ संघाते च, तक्षु त्वक्षु संवरणे इत्येतादृशाः अनेके धातवः सन्ति। धातुपाठे समये समये ते धातवः आगमिष्यन्ति एव। इदानीं प्रकृतस्य धातोः चर्चा विधातव्या। लटि रूपाणि उक्तानि, लिटि इडागम पक्षे रूपाणि उक्तानि एव सिद्धगत्याम् इतिवत्। इदानीम् इडागमा भाव पक्षे बलाद्यार्धातुक विषये रूपं वक्तव्यम्। लिटि मध्यम पुरुषैक वचने सिपः स्थाने थलादेशे थ प्रत्ययः अस्ति, वलादिः आर्धातुकः। तस्य आर्धातुकस्य वलादेः इति नित्यम् इडागमे प्राप्ते स्वरति सूति सूयति धूयोदितो वा इति सूत्रेण धातोः उदित्वात् तस्मात् परस्य वलादेः आर्धातुकस्य थ प्रत्ययस्य इडागमः विकल्पेन भवति। इडागम पक्षे रूपं भवति सिषेधिथ। इडागमा भाव पक्षे इदानीं रूपं किं भविष्यति? इडागमा भावे किं रूपमस्ति? सिषेध थ। अत्र अग्रे प्रक्रिया वक्तव्या। सिषेध थ इत्यत्र किं भवति? थकारस्य स्थाने धकारादेशो भवति। केन भवति? तदर्थं सूत्रमस्ति झषस्तथोर्धोधः। सूत्रेऽस्मिन्
झषः इति एकं पदं। झषः इत्यत्र का विभक्तिः अस्ति? पंचम्येकवचनम्। अग्रे तथोः तश्च थ च तथौ तयोः तथोः षष्ठी द्विवचनम् अस्ति। तदनन्तरं धः अकारः उच्चारणार्थः अस्ति। प्रथमैकवचने रूपम् अस्ति धः धकारादेशः भवति। अग्रे अस्ति अधः न तु दधातेः इति। अधः इत्यस्य अर्थः वृत्तौ लिखितम् अस्ति। अधः अर्थात् धा धातोः दधातेः जुहोत्यादिगणे पतितः यह धा धातुः तस्य न भवति, निषेधः अस्ति तस्य। किं भवति अनेन सूत्रेण? झषः परौ यौ तथौ तयोः तकार थकारयोः स्थाने धकारः आदेशो भवति, दधातिं विहाय। दधातिर्न भवति। झष शब्देन के ग्राह्याः? वर्ग चतुर्थाः वर्णाः। झ भ घ ढ ध सर्वे वर्णाः सर्वेषां पंचानाम् अपि वर्गाणां चतुर्थाः वर्णाः सन्ति। कवर्ग चतुर्थः घः, चवर्ग चतुर्थः झः, टवर्ग चतुर्थः ढः, तवर्ग चतुर्थः धः, पवर्ग चतुर्थः भः। झषः अर्थात वर्ग चतुर्थेभ्यः वर्णेभ्यः परौ यौ तकार थकारौ तयोः स्थाने, तकारस्यापि स्थाने थकारस्यापि स्थाने किं भवति? धकारः आदेशो भवति। सूत्रमिदं घटयतु। सिषेध थ इत्यत्र, सिषेध इत्यत्र धकारः झष वर्तते, तवर्ग चतुर्थः। तस्मात् परः अस्ति थकारः। तस्य थकारस्य स्थाने अनेन सूत्रेण किं भविष्यति? धकारः आदेशो भविष्यति। तदा किं रूपं जातं? सिषेध ध पूर्वधकारस्य झलान् झष् झषि इत्यनेन धकारस्य झस्त्वं भवति धकारः। धकारस्य स्थाने धकारः आदेशो भवति। तर्हि किं रूपं जातं? सिषेध ध सम्मेलने सिषेद्ध इति रूपं जातं मध्यम पुरुषैकवचने। झषस्तथोर्ध्वोदः झषः परयोस्तथयोर्धः स्यात् न तु दधातेः। अधः इत्यस्य अर्थः न तु दधातेः। झष्त्वं पूर्वधकारस्य जलान् झष् झसि इत्यनेन झष्ट्वे कृते रूपं भवति सिषेद्ध। इडागमाभावे इदं रूपम्। इडागम पक्षे तु पूर्वमेव उक्तं सिषेधिथ। तर्हि लिटः रूपाणि सर्वाणि पूर्णानि। यथा थ प्रत्ययः बलादिः आर्धातुकः तथैव अन्ये प्रत्ययाः सन्ति। वस्य आदेशः वः, वसः वसः आदेशः वः, मसः आदेशः मः। तयोरपि इडागमः विकल्पेन भवति। इडागम पक्षे रूपं भवति शिशिधिव शिशिधिम। इडागमाभावे शिशिद्धुव शिशिद्धुम। तत्र तु अस्य सूत्रस्य प्रसङ्गः नास्ति। झषस्तथोर्ध्वोदः इति सूत्रस्य प्रसक्तिः वमयोः प्रत्ययोः परयोस्तु नास्ति। तत्र झस्तु वर्तते धकारः, परन्तु झषः परः न तकारः अस्ति न थकारः अस्ति, अपितु एकत्र वकारः अन्यत्र मकारः अस्ति। अतः इडागमाभावे उत्तम पुरुष द्विवचने रूपं भवति शिशिध्व, बहुवचने भवति शिशिध्म।
लिटः सर्वाणि रूपाणि सम्पन्नानि एवमेव लुटि इडागम पक्षे सेधिता सेधितारौ सेधितारः सेधितासि सेधितास्थः सेधितास्थ सेधितास्मि सेधितास्वः सेधितास्मः। इडागमा भावे सेध ता तत्र झषस्तथोर्ध्वधः इति सूत्रेण झष यः धकारः तस्मात् परः यः तकारः ता इत्यत्र तकारः तस्य तकारस्य धकारादेशो भवति पूर्वधकारस्य जस्त्वं भवति रूपं भवति सेद्धा सर्वाणि रूपाणि सेद्धा सेद्धारौ सेद्धारः सेद्धासि सेद्धास्थः सेद्धास्थ सेद्धास्मि सेद्धास्वः सेद्धास्मः। एवमेव लृटि इडागम पक्षे सेधिष्यति सेधिष्यतः सेधिष्यन्ति सेधिष्यसि सेधिष्यतः सेधिष्यतः सेधिष्यामि सेधिष्यावः सेधिष्यामः। इडागमा भावे सेध स्यति इत्यत्र झषस्तथोर्ध्वधः इति सूत्र से प्रसंगः नास्ति यतो हि झषः परः तकारो वा थकारो वा नास्ति सकारः अस्ति अतः धकारस्य चर्त्वं भवति खरिच इति चर्त्वेन धकारस्य तकारो भवति रूपं भवति सेत्स्यति सेत्स्यति सेत्स्यतः सेत्स्यन्ति सेत्स्यसि सेत्स्यथः सेत्स्यथ सेत्स्यामि सेत्स्यावः सेत्स्यामः। लृटि रूपाणि जातानि अनन्तरम् अस्ति लोट लकारः अयं तु सार्वधातुक लकारो वर्तते अत्र तु इडागमस्य प्रसंगः एव नास्ति अस्य रूपाणि तु तथैव भवन्ति यथा सिद्धगत्याम् इति धातोः सेधतु सेधतात् सेधतां सेधन्तु सेध सेधतात् सेधतं सेधत सेधानि सेधाव सेधाम। एवमेव लङि अपि असेधत असेधताम असेधन असेधः असेधतम असेधत असेधम असेधाव असेधाम। विधिलिंगी अपि सेधेत सेधेताम सेधेयु सेधे सेधेतम सेधेत सेधेयम सेधेव सेधेम। आशीर्लिंगी अपि इतः प्रसंगः नास्ति यतो हि तत्र यासुट् वर्तते यासुडागमेन प्रत्ययः बलादिः नास्ति अतः तत्र रूपं भवति सिद्ध्यात् सिद्ध्यास्तं सिद्ध्यासु सिद्ध्याः सिद्ध्यास्तं सिद्ध्यास्त सिद्ध्यासं सिद्ध्यास्व सिद्ध्यास्म। लुङि इदागम पक्षे तु रूपाणि उक्तानि सिद्धगत्याम् इतिवत् अस्यापि रूपं भवति असेधित असेधिष्टाम असेधिषुः असेधिः असेधिष्टम असेधिष्ट असेधिषम असेधिष्व असेधिष्म। इड भाव पक्षे रूपाणि वक्तव्यानि। इड भाव पक्षे रूपं किं भवति रूपम् उक्तम् प्रथम पुरुषैक वचने रूपं दत्तमस्ति असैत् सीत् सिद्ध धातुः लुङ् लकारः लुङ् लङ् लृङ् छुरुदात्तः इति अडागमः लुङः स्थाने प्रथम पुरुषैक वचने तिप् तिप्पे तिपः अनुबन्धलोपे तिः तस्यापि तश्च इति इकारलोपः त इति अवशिष्टम् अ सिद्ध त चेलुङि इति चलौ तस्य स्थाने चलेः सिच् इति सिचि अ सिद्ध स त इति रूपं जातम्। सिचः बलाद्यार्धातुकत्वात् आर्धातुकस्य बलादेः इति नित्यम् इडागमे प्राप्ते तं बाधित्वा स्वरति सूति सूयति धूयोदितो वा इति धातोः उदित्वात् सिचः विकल्पेन भवति इडागमः। त इडागमा भाव पक्षे इदं रूपम् अ सिद्ध स त इति वर्तते। इडागमः यदा न भवति तदा अग्रे किं भवति धातोः सिद्ध इत्यस्य यः उपधाभूतः इकारः तस्य वृद्धिर्भवति। वद
व्रज हलन्तस्याच। हलन्तो यो धातुः सिध इति तस्य धातोः यः अच इकारः तस्य इकारस्य स्थाने वृद्धिर्भवति ऐकारः। वृद्धौ कृतायां रूपं जायते असैध स त तकारस्य अप्रिक्तत्वात् हलः ईडागमो भवति। अस्ति सिचो प्रिक्ते रूपं भवति असैध स इ त स इ त इत्यत्र सम्मेलने शीत इति रूपम् असैध शीत धकारस्य हरिच इति चर्त्वे तकारे असैत शीत सम्मेलने रूपं सिद्धम असैत शीत। इदागम पक्षे तो वृद्धिर् न भवति। कुतो न भवति? इदागम पक्षे वद ब्रज हलन्तस्याच इति सूत्रेण वृद्धिर्भवति न भवति। कुतो न भवति? केन निषिध्यते सा वृद्धिः? नेति इडादौ सिचि वृद्धिर्न भवति। अतः तत्र उपधायाः गुणो भवति पुगन्त लघु पदस्य च इति। इडागमाभाव पक्षे वृद्धिर्भवति। असैत शीत इति रूपं जातं प्रथम पुरुषैक वचने। अग्रे द्विवचने असैध स ताम् इति रूपम् अस्ति। तशः आदेशः तां वर्तते सिच वर्तते सिद्ध धातोः इकारस्य वदव्रज इति वृद्धिर्जाता रूपं किं जातम् असैध स ताम्। अत्र अग्रे का प्रक्रिया भवति इति दर्शयति। झलो झलि सूत्रमस्ति। पदद्वयम् अस्ति। सूत्रस्य अर्थः अस्ति झलः परस्य सस्य लोपो भवति झलि परे। घटयतु असैध स ताम्। झल अस्ति धकारः तस्मात् परः अस्ति सकारः तस्य सकारस्य लोपो भवति। कस्मिन् परे? झलि परे। परः अपि झल वर्तते। कः? तकारः। तकारे झलि परे झलः धकारात् परस्य सिचः सकारस्य लोपो भवति। सूत्रं घटितम् असैध स ताम्। झल अस्ति धकारः तस्मात् परः अस्ति सकारः सकारात् परः अस्ति झल तकारः। तो सकारात् पूर्वम् अपि झल सकारात् परम् अपि झल अस्ति। अतः झल मध्यस्थस्य झलोर् मध्ये स्थितस्य सकारस्य लोपो भवति झलो झलि इति सूत्रेण। अत्र सूत्रे संयोगान्तस्य लोपः इति सूत्रात् लोपः इति अनुवृत्तम् अस्ति। रात् सस्य इति सूत्रात् सस्य इति अनुवृत्तम् अस्ति। अतः सकारस्य लोपो भवति अनेन सूत्रेण। सकार लोपे कृते किं रूपं जातम् असैध ताम्। अत्र इदं सूत्रं प्रवर्तते झषस्तथोर्ध्वः। झस् वर्तते धकारः तस्मात् परः अस्ति तकारः तस्य तकारस्य भवति धकारः असैध धाम्। पूर्व धकारस्य जस्त्वं रूपं भवति असैद्धाम्। एक वचने असैत्सीत् द्विवचने असैद्धाम् बहुवचने असैत्सुः। तथैव प्रक्रिया वर्तते। अडागमः अस्ति सिद्ध धातोः इकारस्य वदव्रज इति वृद्धौ कृतायां सैध असैध स अग्रे उस झेः स्थाने सिजभ्यस्त विधिभ्यश्च सिचः परस्य झेः जुसादेशो भवति अनुबन्ध लोपे इति उस अवशिष्यते। असैध स उस इत्यस्यां स्थितौ अत्र तु न झषस्तथोर्ध्वोधः इत्यस्य प्रसङ्गः अस्ति नापि झलो झलि इत्यस्य प्रसङ्गः अस्ति। यतोहि झलः परः तकारो थकारो वा नास्ति। झल अस्ति
धकारः धातोः धकारः तस्मात् परः अस्ति सिचः सकारः तकारः तकारो वा नास्ति अतः झषस् तथोर्धोधः इत्यस्य प्रसंगः नास्ति झलो झलि इत्यस्यापि नास्ति झल अस्ति धकारः तस्मात् परः अस्ति सकारः परंतु सकारात् परः झल नास्ति अतः झलोर मध्यस्थत्वाभावात् सकारस्य अत्र लोपो न भवति असैद स उस वर्तते दकारस्य खरिच इति चर्त्वं दकारस्य तकारः असैत स उस सम्मेलने असैत सुस् सकारस्य ऋत्वे विसर्गे असैत सुः इति रूपम् प्रथम पुरुषे असैत सीत असैत धाम असैत सुः एवमेव मध्यम पुरुषे असैत सिः यथा प्रथम पुरुषे असैत सीत तत्र तिपः तकारः वर्तते मध्यम पुरुषे सिपः सकारः वर्तते सकारस्य ऋत्वः ऋत्वं ऋत्वरेफस्य विसर्गो भवति रूपं भवति असैत्सिः द्विवचने थशः स्थाने तमादेशे असैध स तम झलो झलि सकार लोपे असैध तम झषस् तथोर्धोधः इति तकारस्य धकारे पूर्व धकारस्य जस्त्वे असैद्धम् एवमेव मध्यम पुरुष बहुवचने थस्य स्थाने तादेशे असैध स त सकारस्य झलो झलि इति लोपे तकारस्य स्थाने झषस् तथोर्धोधः इति धकारादेशे असैध ध पूर्व धकारस्य जस्त्वे असैध इति रूपम् मध्यम पुरुषे रूपाणि जातानि असैत्सिः असैद्धम् असैद्ध उत्तम पुरुषे मिपः स्थाने अमादेशे असैध स अम अत्रापि सकारे परे पूर्व धकारस्य चर्त्वे वर्ण सम्मेलने रूपं भवति असैत सम एवं द्विवचने बहुवचने व प्रत्यय म प्रत्यय परे असैत स्व असैत स्म इति रूपाणि सर्वाणि सिद्धानि लुङि रूपाणि जातानि इडागमा भाव पक्षे असैत सीत असैत धाम असैत सुः असैत सिः असैत धम असैत असैद्ध असैत सम असैत स्व असैत स्म एवं लिंगि इट पक्षे रूपाणि उक्तानि अशेदिष्यत इत्यादीनि इडागमा भाव पक्षे रूपं भवति असेत्स्यत असेत्स्यताम असेत्स्यन् असेत्स्यः असेत्स्यतम असेत्स्यत असेत्स्यम् असेत्स्याव असेत्स्याम एवं च सिद्धू शास्त्रे मांगल्ये च इत्यस्य इदागम पक्षे अपि इदागमा भाव पक्षे अपि सर्वाणि रूपाणि उक्तानि यदि केचन प्रश्नाः स्युः तर्हि भवद्भिः नूनं प्रष्टव्याः अत्रैव पाठः अद्य पूर्यते ओम शांति शांति शांति।